अस्मच्छ्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिराङ्गुरं टीकां शिशिहितां कुर्वे तर्कसङ्ग्रह दीपिका। एतत् मोक्षप्रकरण दीपिकायाः चर्मभागे वर्तते। पदार्थज्ञानस्य परमं प्रयोजनं मोक्षः। एतावत्पर्यन्तं पदार्थानां ज्ञानम् उक्तं खलु। पदार्थज्ञानस्य किं प्रयोजनम् इत्युक्ते परमं प्रयोजनं मोक्षः इति वदति। गौणप्रयोजनं तु शास्त्रादिषु वादिजयम् इत्यादिकं स्वीकर्तुं शक्यते, किन्तु परमं प्रयोजनं तु सर्वशास्त्राणां सर्वदर्शनानां मोक्षः एव भवति। तथा हि आत्मावारे द्रष्टव्यः, श्रोतव्यः, मन्तव्यः, निदिध्यासितव्यः इति श्रुत्या श्रवणादीनाम् आत्मसाक्षात्कारहेतुत्वबोधनात्। अत्र मैत्रेयीं प्रति क्वचित् उच्यते, गार्ग्यं प्रति इत्यपि उच्यते। तत्र उक्तं स्यात्, अरे आत्मा द्रष्टव्यः, आत्मा द्रष्टव्यः। कथं द्रष्टव्यः इत्युक्ते श्रोतव्यः, तस्मिन् विषये श्रोतव्यः भवति, मन्तव्यः, पुनः पुनः मननं करणं तत्र आवश्यकं भवति। तदनन्तरं निदिध्यासितव्यः, ध्यानमपि करणं भवति इति श्रुतिः वर्तते। तेन श्रवणादीनाम् आत्मसाक्षात्कारहेतुत्वबोधनं। श्रुतिवाक्येन अस्माकं किं लभ्यते? श्रवणादीनाम्। एवं श्रवणं कर्तुं यदि श्रवणेन इत्युक्ते श्रोतुम् इच्छा भवति खलु अस्माकं, पुनः पुनः श्रवणेन आत्मसाक्षात्कारहेतुः तत्र बोधयति इति तत्र वदति। श्रवणेन बोधयति। श्रुत्या इत्युक्ते वेदेन देहादिविलक्षणसाक्षात्कारे, देहादिविलक्षण आत्मज्ञाने। देहादि इत्युक्ते किं भवति? आदिपदेन शरीरम् इन्द्रियमपि स्वीकर्तुं शक्यते। स्वभावः ज्ञानं क्षणद्वयावस्थायी खलु भवति इति पठितम्। अपेक्षाज्ञानं तु क्षणत्रयं तिष्ठति, अन्यथा ज्ञानं तु क्षणद्वयावस्थायी, अनन्तरं नश्यति। अतः आत्मसाक्षात्कारः ब्रह्मस्य संस्कारमपि नाशयति। ब्रह्मस्य संस्कारमपि तत्र न वर्तते आत्मसाक्षात्कारः। तदा किं भवति? तेन शरीरादौ आत्मत्वप्रकारस्य आत्मत्व अनुभवः भवति। पूर्व अनुभूतस्य स्मरणमपि किञ्चिदपि न भवति तत्र। येषां सर्वेषामपि तदा प्रयोजकः भवति आत्मतत्त्वसाक्षात्कारः। असम्बन्धप्रयोजकः भवति आत्मतत्त्वसाक्षात्कारः, मोक्षोपयोगः। देहादिविलक्षण आत्मज्ञानेपि असम्भवादिनिवृत्तेः। असम्भवादि इत्युक्ते किं भवति? असम्भवम् इत्युक्ते मिथ्याज्ञानादि स्वीकरणम् इति वक्तुमपि शक्यते। असम्भावना इत्युक्ते अप्रामाण्यबुद्धिः। यदा अप्रामाण्यबुद्धिः तस्य निवृत्तिः भवति इति वेदवाक्यैः किं भवति? शरीरादि अतिरिक्त आत्मबोधकैः, देहादि जडं वर्तते खलु, देहम् इन्द्रियमिति, तेन भिन्नम् आत्मा इति भेददर्शने शरीरादि अतिरिक्त आत्मनः असम्भावनानिवृत्तिः इत्युक्ते तत्र अप्रामाण्यबुद्धिनिवृत्तिः भवति। युक्तिभिः अनुचिन्तनम् युक्तिभिः अनुचिन्तनं भवति। तदा मननमपि करणीयं भवति। तदा मननेन युक्तिभिः अनुचिन्तनेन च आत्मज्ञानं सिद्ध्यति इति। मननं च इत्युक्ते आत्मनः इतरभिन्नत्वेन अनुमानं करणमेव मननम् इत्युच्यते। तत्र आत्मा तदितरभिन्नः, तदा तस्य किं वक्तव्यं? श्रुत्या तदा प्रतिपादितत्वात् इत्याकारकर्माणि अस्माभिः स्वीकर्तुं शक्यते एव। अतः सर्वेषामपि प्रयोजकः भवति आत्मतत्त्वसाक्षात्कारः। प्रथमं जन्म अस्माकं कदा आरब्धः इति केनापि वक्तुं शक्यते वा? तथा प्रमाणत्वमेव तत्र न भवति। अनादिः संसारः, अनादिः जीवः, अनादिः जन्म इत्येव वक्तुं शक्यते। कथम् आरब्धः इति कस्यापि न वक्तुं शक्यते। पूर्वजनगत आत्मत्वभ्रमविषयसंस्कारं वर्तते खलु प्राग्जन्मसु। भ्रमविषयं वर्तते शरीरादिषु इन्द्रियादिषु। उत्तरोत्तरजन्मनि पूर्वजन्म कृत तत्र वासनाप्रयुक्तं किं भवति? तदेव उत्तरोत्तरजन्मनेपि भवति। रागद्वेषमोहादिकवशात्
या प्रवृत्तया देहाः उत्पन्नाः प्राग्जन्मसु इदानीमपि तद्वशात् दृढः संस्कारः यदहम् एवम् एतद् विशिष्टः अस्मै शरीरविशिष्टः इन्द्रियविशिष्टः अहं देही अहम् इन्द्रियवान् इत्यादिकम् अस्माकं भवति। यतः प्राग्जन्मसु तादृशसंस्कारम् अस्माकम् अस्ति इति कारणात् बलवत्तरसंस्कारात् जन्मान्तरेपि तत्र अहम् इन्द्रियवान् अहं देही इति जन्मान्तरेपि स्मरणप्रवृत्त्यादि प्रयोजकः भवति। यदि संस्कारनाशाय श्रवणादिना आत्मदर्शनम् अपेक्षते संस्कारनाशं करणीयं चेत् आत्मदर्शनम् अपेक्षते। कथं भवति? श्रवणादिना इति श्रोतव्यः मन्तव्यः निदिध्यासितव्यः आदिपदेन एवं स्वीकर्तुं शक्यते। तदा शरीरादौ आत्मत्वविषयकसंस्कारसहितस्य अनुभवनाशः भवति। यदा भ्रमः नष्टः शरीरादिविषयेषु आत्मा शरीरात् भिन्नः इति शरीर इन्द्रियेभ्यः भिन्नः इति यदा वदामः रागद्वेषमोहादिकमपि न जायते। यदि रागद्वेषमोहादिकं न जायते दोषाः मिथ्याज्ञानमपि नश्यति। मिथ्याज्ञाननाशे एते गुणाः अपि नश्यन्ति अपि वक्तुं शक्यते। यदि दोषाः न भवति चेत् धर्माधर्मयोः उत्पत्तिः भवति वा? न भवति। यदा रागद्वेषमोहात् न कृतं कर्म इव फलजनकं भवति। यदि तेषां सङ्गतिरेव नास्ति रागद्वेषादिकं नास्ति मिथ्याज्ञानं नास्ति कर्मणः यद्यपि कृतमपि अदृष्ट उत्पादकता वर्तते न। अदृष्ट उत्पादक नाम धर्माधर्मयोः उत्पन्नता तत्र न भवति। अतः न धर्माधर्मोत्पत्तिः कदा। अतः इतः परं यावत् प्रारब्धम् आरब्धम् अदृष्टफलवशात् तद्विना नूतनधर्मस्य उत्पत्तिः कदापि न भवति। दोषप्रयुक्ता प्रवृत्तिः नास्ति खलु। अतः नूतनविषयधर्मस्य उत्पत्तिः न भवति। प्रारब्धभोगानन्तरं किमपि पापपुण्यं न जायते। पापं वा पुण्यं वा कथमपि न भवति। अतः जन्मनः प्रयोजनं नास्ति इति कारणात् यदि अदृष्टमेव नास्ति भोक्तुं सुखं दुःखं वा नास्ति किमपि पापपुण्यं नास्ति प्रारब्धं तु भुक्तमेव आसीत्। अतः जन्मनः प्रयोजनं नास्ति इति कारणात् जन्म तत्र न भवति। तदनन्तरं श्रुत्युपदिष्टयोगविधिना निदिध्यासने कृते तदनन्तरं देहादिविलक्षण आत्मसाक्षात्कारे सति देहादौ अभिमानरूप मिथ्याज्ञाननाशे सति दोषाभावप्रवृत्त्यभावे धर्माधर्मयोः अभावात् जन्म अभावे पूर्वधर्मधर्मयोरनुभवेन नाशे चरमदुःखध्वंसलक्षणः मोक्षः जायते। तदेव मोक्षः चरमदुःखध्वंसः इत्युच्यते। तत्र तदा पूर्वजन्मकृत अदृष्टसमुदायस्य सञ्चितपापमपि सञ्चितकर्मपि वर्तते खलु। तस्य का गतिः भवति इत्युक्ते भोगेनैव खलु नाशः। यदा तस्य आत्मसाक्षात्कारं जातं चेत् नूतनम् अदृष्टं न जायते वयमपि अङ्गीकुर्मः। प्रारब्धं तु भोगेन तस्मिन् जन्मनि समाप्यते तदपि अङ्गीकुर्मः। तत्त्वज्ञानस्य न केवलं मिथ्याज्ञाननाशनम् अपि तु सञ्चितपापमपि नाशयति। अतः सञ्चितपापमपि सञ्चितं प्रारब्धम् आगामि खलु। प्रारब्धं तु तस्मिन् जन्मन्येव तत्र भुक्तम् आसीत्। यदि आगामि कर्म तत्र कर्मणः फलमेव नासीत् कारणात् जन्म एव नास्ति अदृष्टमेव नास्ति कर्म एव नास्ति अदृष्टस्य फलमेव नास्ति। अतः जन्म न भवति। अतः आगामि नास्ति। सञ्चितकर्म वर्तते खलु इत्युक्ते तत्त्वज्ञानं मिथ्याज्ञानेनैव नाशयति इति नास्ति। तत्त्वज्ञानं सञ्चितम् अदृष्टस्यापि नाशयति इति। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा इति गीतायाम् उक्तं खलु। अतः जन्म एव न वर्तते मुक्तः भवति अनुभवेन इत्युक्ते चरमदुःखध्वंसः मोक्षः जायते। चरमदुःखध्वंसः इत्युक्ते तदनन्तरं तस्य दुःखमेव नास्ति। दुःखं नास्ति इति चेत् सुखमपि नास्ति शान्तिरेव स आत्मज्ञानरूपेण प्रवर्तते इति। तदा अनुभवेन इत्युक्ते
साधनान्तरनिषेधाच्च इति तत्र उक्तं ज्ञानमेव मोक्षसाधनं मिथ्याज्ञाननिवृत्तेः ज्ञानमात्रसाधनत्वात् इति अतः मोक्षसाधनं किम् इत्युक्ते मोक्षसाधनं मिथ्याज्ञाननिवृत्तेः नित्यज्ञानस्य नाशः स्यात् तदेव खलु मोक्षः भवेत् ततः ज्ञाननिवृत्तेः ज्ञानमात्रमेव तत्र साधनं भवति कर्म नास्ति वा योगं नास्ति वा योग कर्मयोगं ज्ञानयोगं भक्तियोगं सर्वमेव उक्तं खलु इत्युक्ते तमेव विदित्वा अतिमृत्युमेति नान्यपन्था विद्यते अयनाय इति साधनान्तरनिषेधाच्च तमेव विदित्वा आत्मानमेव विदित्वा अतिमृत्युं येति अन्यः पन्था मोक्षाय न विद्यते इति उक्तं खलु ननु तत् प्राप्तिहेतुर्विज्ञानं कर्म च उक्तं महामुनेः इत्यपि अस्ति खलु कर्मकाण्डमपि उक्तं खलु कर्मयोगमपि उक्तं खलु इति कर्मणोऽपि साधनत्वात् स्मरणात् ज्ञानकर्मणोः समुच्चयः इति चेत् न अतः कर्म यदि कुर्मः चेत् मोक्षः सिद्ध्यति इति चेत् न नित्यनैमित्तिकैरेव कुर्वाणः दुरितक्षयं कर्म एव करोति तेन दुरितक्षयमेव भवति पुनः कर्मणः फलं न प्राप्तं भवति सुखानुभवाय अतः मोक्षसाधनार्थं दुरितक्षयमपि गच्छति चेत् नित्यनैमित्तिकरे कुर्वाणः दुरितक्षयं ज्ञानञ्च विमलीकुर्वन् अभ्यासेन च पास्यते ज्ञानं किं भवति विमलीकुर्वन् स्वच्छं कुर्वन् विमलं कुर्वन् तत्र तदा अभ्यासेन तु अभ्यासेन तु कौन्तेय इति मनः यदा निग्रहीतुं शक्यते तदैव अभ्यासेन आत्मज्ञाने यदि आत्मज्ञानार्थं प्रवृत्तिः अस्ति चेत् तदपि सिद्ध्यति तदेव जन्म मुक्तः भवति अनुभवेन आत्मसाक्षात्कारेण पूर्वधर्माधर्मयोः सञ्चितस्य अन्तिमं दुःखं यद्भवति अन्तिमं दुःखम् इति इन्द्रियादिसमुदायविशिष्टं शरीरं दुःखध्वंसविशिष्टः आत्मा भवति तत्र षड् इन्द्रियाणि षड् विषयाणि षड् ज्ञानानि एतत् सर्वमपि शरीरं सुखं दुःखं सर्वमपि एकविंशतिः वर्तते तत्र षड् इन्द्रियाणि इति षड् विषयाः वर्तन्ते षड् ज्ञानानि वर्तन्ते शरीरं सुखं दुःखं इति एकविंशतिः वर्तन्ते दुःखानि यदा शरीरादिसम्बन्धं न वर्तते चेत् दुःखः अपि न भवति अतः चरमदुःखस्य अभावः मोक्षः इत्युक्तं खलु ज्ञानमेव मोक्षसाधनं मिथ्याज्ञाननिवृत्तेः ज्ञानमात्रसाध्यत्वात् इत्युक्तम् अतः अयं मोक्षः केवलं तत्त्वज्ञानेनैव सिद्ध्यति मिथ्याज्ञाननाशात् दोषाणाम् अभावः भवति अतः प्रवृत्त्यभावः भवति प्रवृत्त्यभावः अस्ति चेत् प्रवृत्तिरेव नास्ति चेत् जन्माभावः भवति जन्म एव नास्ति चेत् दुःखाभावः भवति दुःखजन्मप्रवृत्तिदोषमिथ्याज्ञानानाम् उत्तरोत्तरम् अपाये तदनन्तरावायात् अपवर्गः इत्युक्ते तदेव विद्यात्मना कर्मणा ज्ञानसाध्यत्वे ज्ञानद्वारा एव मोक्षं स्यात् तस्मात् अत्र तस्मात् पदार्थज्ञानस्य मोक्षः परमं प्रयोजनमिति सर्वं रमणीयम् इति उक्तं तदा दुःखमूलं किं भवति जन्म भवति जन्ममूलम् अस्माकं प्रवृत्तिः भवति प्रवृत्तिरेव खलु सुखं धर्मः वा अधर्मः वा जायते सुखं वा दुःखं वा जायते प्रवृत्तिमूलात् दोषः दोषमूलं मिथ्याज्ञानं यदि विपरीतक्रमेण दुःखनाशः आत्मनाशः एव मोक्षः भवति विपरीतक्रमेण इत्युक्ते मिथ्याज्ञानं न्यासे प्रवृत्तिः न भवति प्रवृत्तिः न स्यात् चेत् जन्म न भवति जन्म न भवति चेत् दुःखमपि न भवति तदेव मोक्षः तमेव आत्मानं विदित्वा अतिमृत्युमेति नान्यपन्था विद्यते नाय इति साधनान्तरनिषेधाच्च इत्युक्तं खलु अतः स्मृत्यन्तरे मोक्षहेतुत्वेन कर्मणामपि कथनं वर्तते खलु इत्युक्ते तत् प्रतिपादिते हेतुविज्ञानं कर्म च उक्तं महामुने इत्युक्ते विज्ञानं तत्त्वसाक्षात्कारः कर्म च वर्णादिषु विहित तत्तत् कर्माणि मिलित्वा मोक्षः जायते इत्युक्ते नित्यनैमित्तिकैरेव कुर्वाणः दुरितक्षयं ज्ञानं च
विमलीकुर्वन् विमलीकुर्वन् इत्युक्ते स्वच्छं कुर्वन् इत्युक्ते सञ्चितनाशमपि कुर्वन् इति स्वीकरणीयं भवति। अभ्यासाय च पाचयेत् अभ्यासात् पाचयेत् इत्युक्ते पक्वविज्ञानं विज्ञानं पक्वं स्यात् तदा कैवल्यं लभते नरः इति। पक्वविज्ञानम् इत्युक्ते किं भवति तदा पाचयेत् इत्युक्ते पक्वविज्ञानं भवति। तदा एवम् अस्माकं यदि अभ्यासात् पक्वविज्ञानं कैवल्यं लभते नाथ नूतनदुरिताभावे तज्जन्मनि आरब्धदुर्दक्षयार्थं नित्यनैमित्तिककर्माणाम् अनुष्ठानं प्रारब्धस्य दुर्दक्षयार्थं तद्भवति। तत्त्वज्ञानस्य अभ्यासेन किं भवति नूतनं दुःखं नोत्पद्येत् तथा प्रवर्तनीयं। पुनः नूतनं दुःखं नोत्पद्येत् इत्युक्ते नूतनः अधर्मः वा किमपि तत्र न स्यात् इति तत्र एवं प्रवर्तनीयः। अनया श्रुत्या कर्मणां दुर्दक्षयकारणता दर्शित मोक्षप्रतिबन्धकनिवारणत्वमेव अस्ति। तत्त्वज्ञानसहकारिता मात्रमेव भवति। अतः मुक्तिकारणत्वं नास्ति मुक्तिप्रयोजकत्वं नास्ति। कथमिति चेत् तत्त्वज्ञानम् उत्पादयति तेन तत्र मोक्षः भवति इति। मुक्तिकारणम् एतत् पदार्थज्ञानं न भवति किन्तु तत्त्वज्ञानं भवति तत्कारणवशात् मुक्तिः भवति इति तत्र उक्तम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। धन्यवादाः।